मंगलाचरण चिंता चिंता नान्ताहो यत्तानां भुजनेन ध्यानान्तान्निजाचार्यान् प्रणमामि मुहुर्मुहुः यदनुग्रहतो जन्तु सर्वदुःखादिभो भवेत् तमहं सर्वदा वन्दे श्रीमद्वल्लभनन्दनम् अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं येन तस्मै गुरवे नमः नमामि हृदये शेषे नीलाक्षीराब्धिशयनं लक्ष्मीसहस्रलीलाभि देवमानं कलानिधिं चतुर्भिश्च त्रिभिस्तथा सर्वैर्विराजते रोषौ पंचदानवे नमः। धन्यवाद प्रणाम लालन हूँ कीर्तन करूँ। हाँ करो। जाको मन लाग्यो गोपाल सो ताहि और कैसे भावे रे जाको मन लाग्यो गोपाल सो ताहि और कैसे भावे रे लेकर मीन दूध में राखो जल बीनु रचु नहीं पावेरी जाको मन लाग्यो गोपाल सो लेकर मीन दूध में राखो जल बिनु सचु नहीं पावे ताहि और कैसे भावे जो सुरारन भूमि चलता है पीरन काहू जनावेरी जो सुरारन भूमि चलता है पीरन काहू जनावेरी जो गुंगो खाय रहता है मुख न स्वाद बतावेरी ताहि और कैसे भावेरी जो गुर खाय रहत है मुख न स्वाद बतावेरी ताहि और कैसे भावेरी जैसे सरिता मिली सिंधु में उलटी प्रवाह नावेरी जैसे सरिता मिली सिंधु में उलटी प्रवाह नावेरी तेजै सुर कमल मुख निरखत चितैत उतना दुलावेरी
ताहि और कैसे भावे सूर कमल मुख निरखत इत उतर डुलावे ताहि और कैसे भावे जाको मन लाग्यो गोपाल सो ताहि और कैसे भावे લાલ થઈ ગયો હું પ્રસંગ કરું હા કરો કેનો કરીશ દામોદર સરસાણીજી નો આઠમો પ્રસંગ एक समय से गोसाई जी बैठे हैं जब दामोदर दास ने कही महाराज अपनो मार्ग निसंगता को नाही रूप प्रकट करता है और कही जो एक समय श्री महाराज महाप्रभुजी पौधे हते तब श्री गोवर्धन जी आप कहे जो जीव को उद्धार करो लीला करता अवलंबन शुद्धि करता उद्दीपन भावया प्रकार डेढ़ श्लोक कहे श्रावण सामले पक्षे एकादक्षा महानिशि साक्षात भगवता प्रोक्तम तदप्सरस उच्यते ब्रह्म संबंध करणात् सर्वेषां देह जीवयो यह बीज श्लोक में सब आयो આમાંથી શીખ મળે છે કે આપણે જે ઠાકુરજી આજ્ઞા કરે આપણે કરવી જોઈએ હા બરાબર સુંદર મને આમાંથી સમજ ના આવ્યો કે નિસંગતા को नाही रूप प्रकट करता है तो ई समझ में ना आयो ने जो जीव को लीला करता अवलंबन शुद्धि करता उद्दीपन भावया उद्दीपन भावया भाव ये आटलो समझ में ना समझમાં કઈ વાંધો નહીં અને એમાંથી જે શબ્દ સમજમાં આવ્યા હોય ને એ કર शब्द से जीव आत्मा प्राण ने સ્વીકાર લીએ છે એને એટલે એને જીવાત્મા બી કહેવાય છે આત્મા જીવ એક લોકમાંથી બીજા લોક અને એક શરીરમાંથી બીજા શરીરમાં જઈ શકે છે जीव चेतन ब्रह्मनो चेतन છે સચ્ચિદાનંદ બ્રહ્મનો ચેતન છે અને આ જીવ ઇન્દ્રિયોથી સુખ દુઃખનો ભોગ એટલે સુખ દુઃખનો ભોગ એટલે લીએ છે સુખ દુઃખ અને જીવ આપણું શરીર ને ઇન્દ્રિયોને સ્વીકૃત કરે છે સરખો કરે છે લાઈન થઈ ગયું ઠીક છે હવે આગળ श्री गोपीजन वल्लभाष्टकम श्री गोपीजन वल्लभाष्टकम
सरोजनेत्राय कृपायुताय मन्दारमालापरिभूषिताय उदारहासाय लसन्मुखाय नमोऽस्तु गोपीजनवल्लभाय। आनन्दनन्दादिकदायकाय बकीबकप्राणविनाशकाय मृगेन्द्रहस्ताग्रजभूषणाय नमोऽस्तु गोपीजनवल्लभाय। गोपाल गोपाललीलाकृतकोटुकाय गोपालकाजीवनजीवनाय गम्याय नवप्रियाय नमोस्तु गोपीजनवल्लभाय। करो बच्चा मान थे समझ मथानभण्डाखिलरञ्जनाय हैयङ्गवीनाशनरञ्जनाय गोस्वादुदुग्धामृतपोषिताय नमोऽस्तु गोपीजनवल्लभाय। कलिन्दजाकुलकुतूहलाय किशोररूपाय मनोहराय पीशङ्कवस्त्राय नरोत्तमाय नमोऽस्तु गोपीजनवल्लभाय। धराधराभाय धराधराय शृङ्गारहारावलिशोभिताय समस्तगङ्गोत्तिषुलक्षणाय नमोऽस्तु गोपीजनवल्लभाय। गर्गोक्ति गर्ग છે ને गर्ग गर्ग કહેવાય ને ઋષિનું નામ તો गर्गोक्ति गर्गोक्तिसुलक्षणाय करो इभेन्द्रकुम्भस्थलखण्डनाय विदेशवृन्दावनमण्डनाय हंसाय कंसासुरमर्दनाय नमोऽस्तु गोपीजनवल्लभाय। श्रीदेवकीसूनुविमोक्षणाय सत्तोद्वाक्रूरवरप्रदाय गन्धस्य गदासिशङ्खाब्जचतुर्भुजाय नमोऽस्तु गोपीजनवल्लभाय। इति श्रीहरिभक्तं श्रीमन् गोपीजनवल्लभाष्टकं सम्पूर्णम्। पुष्टिप्रवाह मर्यादा भेदः। पुष्टिप्रवाह मर्यादा विशेषेण पृथक् पृथक् जीवदेह क्रियाभेदैः प्रवाहेन फलेन च। वक्ष्यामि सर्वसन्देहं न भविष्यन्ति यच्छते भक्तिमार्गस्य कथनात् पुष्टिरस्तीति निश्चयः। द्वौ भूतसर्गावित्युक्तेः प्रवाहोऽपि व्यवस्थितः वेदस्य विद्यमानत्वात् मर्यादापि व्यवस्थिता। कच्चिदेव हि भक्तो हि यो मद्भक्त इति ऋणात् सर्वत्रोत्कर्षकथनात् पुष्टिरस्तीति निश्चयः। न सर्वोत्तः प्रवाहादि भिन्नो वेदाच्च भेदतः यदा यस्येते वचनात् नाहं वेदैरिति ऋणात्। मार्गैकत्वेऽपि चैदत्नौ तनु भक्त्यागमौ मतौ न तद्युक्तं सूत्रतो हि भिन्नो युक्त्या हि वैदिकः।
जीवदेह कृतीनां च भिन्नत्वं नित्यता श्रुतेः यथा तद्वत् पुष्टिमार्गे द्वयोरपि निषेधतः। प्रमाणभेदात् भिन्नो हि पुष्टिमार्गो निरूपितः। सर्गभेदं प्रवक्ष्यामि स्वरूपाङ्गक्रियायुतम्। इच्छामात्रेण मनसा प्रवाहं सृष्टवान् हरिः वचसा वेदमार्गं हि पुष्टिं कायेन निश्चयः। मूले छात्रः फलं लोके वेदोक्तं वेदिकेऽपि च कायेन तु फलं पुष्टौ भिन्ने छातोऽपि नैकधा। तान् अहं दुष्टो वाक्यात् भिन्ना जीवाः प्रवाहिनः अत एवेतरो भिन्नौ सान्तौ मोक्षौ प्रवेशतः। तस्मात् प्रवेशतः। शांति शांति से बोलो, उतावळ नहीं करो। तस्मात् जीवाः पुष्टिमार्गे भिन्ना एव न संशयः। भगवद्रूपसेवार्थं तत्सृष्टे नान्यथा भवेत्। स्वरूपेणावतारेण लिंगेन च गुणेन च तारतम्यं न स्वरूपे देहे तारतम्यं न स्वरूपे देहे वा तत्क्रियासु वा। तथापि यावता कार्यं तावत् तस्य करोति देहि द्विधा शुद्धमिश्र भेदान् विश्वात् त्रिधा पुनः। देहि देहि नहीं देहि वारंवार धीमे धीमे पाठ करो તમે તો સારું રહેશે। प्रवाहादिविभेदेन भगवत्कार्यसिद्धये पुष्ट्या विमिश्राः सर्वज्ञाः प्रवाहेण क्रियारताः। मर्यादया गुणज्ञास्ते शुद्धा प्रेम्णाति दुर्लभा एवं सर्वस्तु तेषां हि फलं त्वत्र निरूप्यते। भगवानेव हि फलं स यथा विर्भुवि गुणस्वरूपभेदेन तथा तेषां फलं भवेत्। आसक्तौ भगवान् एव शापं दापयति क्वचित् अहङ्कारेऽथवा लोके तन्मार्गस्थापनाय हि। करो। न ते पाषण्डतान् यान्ति न च रोगाद्युपद्रवाः महानुभावाः प्रायेण शास्त्रं शुद्धत्वहेतवे। भगवत्तारतम्येन तारतम्यं भजन्ति लौकिकत्वं वैदिकत्वं कापट्यात् तेषु नान्यथा। वैष्णवत्वं हि सहजं ततोऽन्यत्र विपर्ययः। संबंधिनस्तु ये जीवा प्रवाहस्थाः तथा परे। शास्त्रे शब्दवाच्यास्ते
सर्वे सर्ववर्त्मसु क्षणात् सर्वत्र आयान्ति रुचि तेषां न कुत्रचित्। कर्षणी शब्द वाक्यास्ते ते सर्वे सर्वत्मसु क्षणात् सर्वत्वमायान्ति तेषां न कुत्रचित्। करो લાલા નકલ કચ કરાવ્યું. હા પણ આ તમારું થયેલું છે ને, તો બોલી નતા શકતા એટલે. ચર્ષણી શબ્દ વાચ્યાસ્તે તે સર્વે સર્વવત્મસુ ક્ષણાत् સર્વત્વમ આયાન્તિ रुचिस्तेषां न कुत्रचित्। नहीं પછી આ તેષામ ક્રિયાનુસારેણનું થઈ ગયું છે ને તમારું, એક લાઈન થઈ ગઈ છે ને, એ બોલી દો એ પણ બોલતું હોય. तेषां क्रियानुसारेण सर्वत्र सकलं फलं प्रवाहस्थान् प्रवक्ष्यामि स्वरूपांग क्रियायुतान्। जीवास्ते जीवास्ते ह्यासुराः આમાં હિ અને આસુરાહ એટલે હ્યાસુરાહ. આમાં હ ય સ અને ર એટલું છે, એટલે હ ને ય આપણે ભેગું બોલવાનું છે. હ્યાસુરાહ હ્યાસુરાહ. जीवास्ते ह्यासुराः सर्वे प्रवृत्तिं चेति वर्णिताः जीवास्ते ह्यासुराः सर्वे प्रवृत्तिं चेति वर्णिताः प्रवृत्तिं चेति वर्णिताः जीवास्ते ह्यासुराः सर्वे प्रवृत्तिं चेति वर्णिताः. થયું? जी लालू. जीवास्ते ह्यासुराः सर्वे प्रवृत्तिञ्चेति वर्णिताः. जीवास्ते ह्यासुराः सर्वे प्रवृत्तिं चेति वर्णिताः. जीवास्ते ह्यासुराः सर्वे प्रवृत्तिं
तेति वर्णिताः। जीवास्ते ह्यासुराः सर्वे प्रवृत्तिञ्चेति वर्णिताः। ते च द्विधा ते च द्विधा ते च द्विधा ते च द्विधा प्रकीर्त्यन्ते प्रकीर्त्यन्ते कीर्त्यन्ते प्रकीर्त्यन्ते प्रकीर्त्यन्ते ते च द्विधा प्रकीर्त्यन्ते। હવે ફરીથી હ અને ય ભેગું બોલવાનું છે. યજ્ઞ હિ અને અજ્ઞ છે એટલે યજ્ઞ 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 દુર્ગ્ય યજ્ઞ દુર્ગ્ય યજ્ઞ દુર્ગ્ય विभेदतः ते च द्विधा अशुद्ध न बोलो हूँ बोलू छू ध्यान दो आमा लख्यू छे ई वाँचो नहीं तो पछी शू छे सदा अशुद्ध ज रहेशे ते च द्विधा प्रकीर्त्यन्ते यज्ञ दुर्ग्य यज्ञ दुर्ग्य यज्ञ दुर्ग्य यज्ञ दुर्ग्य विभेदतः थयुं ते च द्विधा प्रकीर्त्यन्ते यज्ञ दुर्ग्य विभेदतः। ते च द्विधा प्रकीर्त्यन्ते यज्ञ दुर्ग्य विभेदते विभेदतः द्विधा प्रकीर्त्यन्ते यज्ञ दुर्ग्य विभेदतः। ते च द्विधा प्रकीर्त्यन्ते यज्ञ दुर्ग्य विभेदतः। तने बोलवू छे नहीं चलो तो आखू बोली लो हवे जीवास्ते ह्यासुराः सर्वे प्रवृत्तिञ्चेति वर्णिताः ते च द्विधा प्रकीर्त्यन्ते यज्ञ दुर्ग्य विभेदतः।
जीवास्ते ह्यासुरा जीवास्ते ह्यासुराः सर्वे प्रवृत्तिं चेति वर्णिताः ते च द्विधा प्रकीर्त्यन्ते यज्ञ-दुर्ग-विभेदतः। जीवास्ते ह्यासुरा सर्वे जीवास्ते ह्यासुरा सर्वे प्रवृत्तिं चेति वर्ण्यता ते च द्विधा प्रकीर्त्यन्ते यज्ञ-दुर्ग-विभेदतः। यज्ञ ठीक છે यज्ञ जीवास्ते ह्यासुराः सर्वे प्रवृत्तिं चेति वर्णिता ते च द्विधा प्रकीर्त्यन्ते यज्ञ-दुर्ग-विभेदतः। ઠીક છે આજે સમય થયો છે તો આજનો ક્રમ અહીંયા રાખીએ છીએ।